ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु चातुरर्थिकप्रकरणं पठन्तः स्मः। अस्माकं क्रमे अस्य चातुरर्थिकप्रकरणस्य षष्ठः पाठः गतपाठः प्रवृत्तः। तस्मिन् षष्ठे पाठे वयं सूत्रं पठितवन्तः। योगप्रमाणे च तदभावे दर्शनं स्यात् इति। तस्य सूत्रस्य विषये ग्रन्थकारेण यदुक्तं तद् इत्थम् अस्माभिः पठितं। यदि हि योगस्य अवयवार्थस्य इदं बोधकं स्यात् तदा तदभावे न दृश्येत इति। एवं किल, नाम योगस्य नाम सम्बन्धस्य। यथा पञ्चालानां देशः अथवा पञ्चालानां जनपदः पञ्चालाः इति, परन्तु तस्मिन् अधुना पञ्चालाः न सन्ति, पञ्चालभिन्नाः केचन सन्ति। पञ्चालाः नाम क्षत्रियाः, तद् क्षत्रियभिन्नाः यदि सन्ति तर्हि तदभावे तु तर्हि प्रत्ययः एव न दृश्येत, परन्तु तथा न भवति। पञ्चालाः तत्र न सन्ति चेदपि तस्य प्रान्तस्य नाम पञ्चालाः इत्युच्यते, एवं किल। अतः एतदपि अशिष्यम् अर्थात् शासितुम् अयोग्यम्। अतः लुब्योगाप्रख्यानात् इति यत् पूर्वम् उक्तं तद् तस्य एव पोषणम् एतेन सूत्रेण अपि कृतं, तस्य अर्थस्य पोषणम् एव एतेन सूत्रेण कृतं। नाम लुबपि न वक्तव्यः, तर्हि सः अपि यथा लोके व्यवह्रियमाणः अस्ति, नाम सा संज्ञा यथा लोके व्यवह्रियमाणा वर्तते तथैव अत्रापि स्वीकर्तव्या इति। ततः परम् अस्माभिः सूत्रं तत्र पठितं। प्रधानप्रत्ययार्थवचनमर्थस्यान्यप्रमाणत्वात् इति। तत्र ग्रन्थकारेण उक्तं प्रत्ययार्थः प्रधानम् इत्येवं रूपं वचनम् अशिष्यं नाम शासितुम् अयोग्यम्। अर्थात् प्रत्ययस्य अर्थः प्रधानः वा प्रकृतेः अर्थः प्रधानः वा इति, अथवा किम् इदम् उपसर्जनत्वं भजते, इदम् अनुपसर्जनत्वं भजते इत्यपि शासितुम् अशक्यं। कुतः? अर्थस्य लोकतः एव सिद्धेः, नाम यः अर्थः ग्राह्यः सः अर्थः तु लोकादेव सिद्धः भवति। तदर्थं शास्त्रे तद्विषयकम् अनुशासनं कर्तव्यम् इति नास्ति, नाम यथा यथम् अनुशासनं तत्र कर्तुं न शक्यते इत्यस्मिन् विषये अपि प्राक्तनानाम् आचार्याणां मतस्य खण्डनम् आचार्येण कृतं। ततः परं कालोपसर्जने च तुल्यम् इति सूत्रमपि पठितं। तत्रोक्तम् अतीतायाः रात्रेः पश्चार्धेन आगामिन्याः पूर्वार्धेन च सहितः दिवसः अद्यतनः, अपि च विशेषणम् अर्थात् उपसर्जनम् इत्यादिविधानं यद् पूर्वाचार्यैः कृतं वर्तते, पूर्वाचार्यैः परिभाषितं वर्तते, तादृशम् इदं तत्र विधानम् अपि न कर्तव्यम् इति कथयति। तत्रापि अशिष्यत्वं समानं। यथा नाम पूर्वं लुपः विषये अथवा युक्तवद्भावविषये अशिष्यत्वम् उक्तम्, अर्थात् शासितुम् अशक्यत्वम् इति उक्तं, तर्हि अत्रापि तद्वदेव वर्तते। कुतः? लोकप्रसिद्धेः अन्यप्रमाणत्वात्। अन्यशब्देन तत्र लोकः ग्राह्यते, तस्य प्रमाणत्वादेव अयमपि विषयः स्फुटतां गच्छति इति। अतः तदपि शासितुं तस्यापि शासनं न कर्तव्यम्, अनुशासनं न कर्तव्यं। यथा इदम् अथवा इदमित्थन्तया तस्यापि अनुशासनं कर्तुं नैव शक्यते इति। यतः केचन आचार्याः अद्यतनकालं तत्र तस्य परिधिम् अद्यतनकालस्य कालविशेषं तस्य गणनायाः आरम्भः समापनस्य च समाप्तेः च कालः तस्मिन् लोके एव तत्तद् आचार्येषु अथवा लोके एव तत्तज्जनेषु तस्य कालविषये तत्र इदमित्थन्ता न दृश्यते, इदमित्थन्त्वं न दृश्यते, नाम एवमेव सार्वत्रिकः नियमः एवं न दृश्यते। अतः अस्मिन् विषये
तत्र तत्र अस्माभिः लोकाचारः आचरणीयः भवति। लोकादेव तत्सः यथा लोके गृह्यमाणः भवति अद्यतनकालः अथवा उपसर्जनत्वम् इत्यादि सर्वं, तर्हि लोकादेव तद् अस्माभिः ग्राह्यं भवति इति अर्थः। समीचीनं। ततः तत्र तदनन्तरम् अस्माभिः सूत्रं पठितं विशेषणानां चाजातेः इति। तत्र लुपियुक्तवद्व्यक्तिवचने एतत् सूत्रानन्तरम् इदं सूत्रम् अष्टाध्याय्यां भवति। तत्र लुबर्थस्य विशेषणानामपि तद्वद् लिङ्गवचने स्तः जातिं वर्जयित्वा इति। लुबर्थः कः? पञ्चालाः, गोदौ इत्यादयः लुबर्थाः। यैः जनपदः विवक्षितः भवति तस्य लुबर्थस्य यद् विशेषणं भवति तस्यापि व्यक्तिः वचनं च अर्थात् लिङ्गं संख्या च लुबर्थवदेव भवति, नाम प्रकृतिवदेव भवति इति। अतः पञ्चालाः रमणीयाः इत्युच्यते, गोदौ रमणीयौ इत्युच्यते, परन्तु जातौ तु एषा व्यवस्था नास्ति। जनपदः जातिवाचकः शब्दः, अतः तत्र पञ्चालाः जनपदाः इति नोच्यते, पञ्चालाः जनपदः इत्येव उच्यते। एवमेव गोदौ ग्रामः इत्येव उच्यते, गोदौ ग्रामौ इति नोच्यते। अतः तत्र विशेषणानामपि तत्र लुबर्थः तत्र उक्तं किल, लुबर्थस्य विशेषणानामपि तद्वत् लिङ्गवचने स्तः, नाम लुबर्थप्रकृतेः यथा लिङ्गं वचनं च वर्तते तद्वदेव तस्य विशेषणानामपि भवति इति अस्माभिः तत्र विशेषः कश्चन दृष्टः। ततः परं वार्तिकं पठितं हरीतक्यादिषु व्यक्तिः इति। नाम हरीतक्यादिगणे केचन शब्दाः पठ्यन्ते। तत्र तेषां नाम हरितक्यादयः ये शब्दाः वर्तन्ते तत्र लुपि सति लिङ्गं प्रकृतिवद्भवति, न तु वचनं। नाम लिङ्गमेव केवलं तत्र प्रकृतिवद्भवति, वचनं न। वचनं तु तत्र नाम तत्र भिन्नमपि भवितुम् अर्हति। यथा भवन्तः पश्यन्तु, हरितक्याः फलानि हरितक्याः इति उदाहरणं दृष्टं खलु। तर्हि तत्र हरितक्याः इत्यत्र कः शब्दः? हरितकी। तस्य किं लिङ्गं? स्त्रीलिङ्गम्। अतः तस्य फलानि अपि स्त्रीलिङ्गे एव भवन्ति, हरितक्यः इति। परन्तु प्रकृतेः यत् लिङ्गं वर्तते तत्र प्रकृतेः यत् वचनं वर्तते, हरितक्याः इत्यत्र वचनं किं वर्तते? एकवचनं वर्तते। तद्वचनस्य अतिदेशः तु न भवति, अन्यथा हरितकी इत्येव स्यात्। हरितक्याः फलानि हरितकी इत्येव स्यात्। परन्तु वार्तिकेन किम् उक्तं? हरितक्यादिषु व्यक्तिः। नाम हरितक्यादिषु तत्र केवला प्रकृतिवत् व्यक्तिः एव भवति। नाम प्रकृतेः या व्यक्तिः अर्थात् यल्लिङ्गं तदेव लिङ्गं तत्र निष्पन्नस्य शब्दस्यापि भवति, न तु तत्र फलानि यानि वर्तन्ते तेषां तस्य लिङ्गवत् तत्र लिङ्गं न भवति इति। परन्तु प्रकृतेः यद् वचनं वर्तते तत् वचनम् अत्र नान्तर्भवति। प्रकृतेः वचनम् अस्ति एकवचनं, तद् एकवचनम् अत्र न भवति इति। तदेव व्याख्यात्रापि उक्तम् आसीत् यत् लुपि लिङ्गं प्रकृतिवद्भवति न तु वचनम् इति। केषु? हरितक्यादिषु शब्देषु इति। एतावान् विषयः अस्माभिः गतपाठे पठितः। गतपाठस्य अन्तिमा पङ्क्तिः इत्थम् अस्माभिः दृष्टा। वार्तिकमिदं लुपि लिङ्गं प्रकृतिवद्भवति न तु वचनम् इति शेषः। एवं रीत्या तत्र अस्माभिः दृष्टम्। एवं किल? नैव, व्याख्यायाः गतपङ्क्तिः एवं, नाम गतपाठस्य अन्तिमा पङ्क्तिः व्याख्यायाः एवमासीत्। अत्र प्रत्ययार्थेषु फलेषु प्रकृतिवत् स्त्रीलिङ्गमेव भवति,
न त्वेकवचनम् इति भावः। एषा आसीत् व्याख्यायाः अन्तिमा पङ्क्तिः गतपाठस्य अन्तिमा पङ्क्तिः। नाम तत्र हरितक्यादिषु व्यक्तिः इत्यत्र इति वार्तिकसम्बद्धः समग्रः अपि व्याख्यागतः विचारः अस्माभिः दृष्टः। तत्र पूर्णतया अस्माभिः विमर्शः कृतः। ततः परं तत्र अग्रे अस्माभिः पठनीयं वर्तते। एवञ्च एतावता षष्ठः पाठः सम्पन्नः गतपाठः। इदानीं सप्तमस्य पाठस्य अत्र आरम्भः भवति। चातुरर्थिकप्रकरणस्य तद्धितेषु चातुरर्थिकप्रकरणस्य सप्तमः पाठः अधुना आरभ्यते। अस्तु, तत्र अस्माभिः वार्तिकं पठनीयं। तच्च वार्तिकम् इत्थं भवति। सम्यक् एव खलतिकादिषु वचनम् इति। तत्र खलतिकादिषु इति एकं पदं सप्तमी विभक्तेः बहुवचनान्तं भवति। वचनम् इति प्रथमान्तं भवति। तत्र व्याख्याता कथयति वार्तिकमिदं ततः एषु लुपि प्रकृतिवद्वचनमेव भवति न तु लिङ्गम् इति। नाम गतवार्तिके प्रकृतिवद् व्यक्तिः भवति अर्थात् लिङ्गं भवति इत्युक्तं। प्रकृतवार्तिकेन प्रकृतिवद् वचनं भवति इत्युच्यते। प्रकृतवार्तिकेन प्रकृतिवद् वचनं भवति न तु लिङ्गम् इति भेदः अस्ति द्वयोः अपि वार्तिकयोः। अत एव कथयति एषु अर्थात् केषु खलतिकादिषु। खलतिकादयः केचन शब्दाः वर्तन्ते। तेषु शब्देषु लुपि नाम लुपि सति एवं खलु प्रकृतिवद्वचनमेव भवति न तु लिङ्गम् इति वार्तिकस्य अर्थः उक्तः। इदानीम् उदाहरणं पश्यामः। खलतिकं वनानि इति मूले पश्यन्तु। खलतिकस्य पर्वतस्य अदूरभवं खलतिकं वनानि इति। नाम कश्चन पर्वतः, तस्य नाम खलतिकः। तस्मात् पर्वतात् अदूरभवानि नाम समीपे एव सन्ति यानि वनानि, तानि वनानि खलतिकं वनानि इत्युच्यते। तत्र खलतिकस्य इति प्रकृतिः नाम अस्मात् षष्ठ्यन्तात् सुबन्तात् प्रकृतेः प्रत्ययः क्रियते अण अदूर्भवः इत्यस्मिन् अर्थे। नैव अदूर्भवः आम् एवं तस्मिन्नेव अर्थे। तस्य व्याख्याता कथयति वर्णादिभ्यश्च इति लुप्। वर्णादिभ्यश्च इत्यनेन तस्य लुप् भवति। सम्यक्। अग्रे च कथयति अत्र खलतिकशब्दस्य लुप्तप्रत्ययान्तस्य एवं खलु प्रकृतिवत् पुल्लिङ्गत्वं न भवति इति। एवं किल खलतिशब्दः यः लब्धः तस्य प्रकृतिः का? तत्र खलतिकस्य पर्वतस्य इति खलु। खलतिकस्य इति प्रकृतिः वर्तते। स च कश्चन पर्वतः इति खलु। अतः तस्य किं लिङ्गं वर्तते इति चेत् तस्य पुल्लिङ्गं वर्तते। एवं किल। खलतिकः पर्वतः इति यदि कथयामः तर्हि खलतिक इत्यस्य पुल्लिङ्गत्वं वर्तते। तर्हि प्रकृते तस्य लिङ्गवत् लिङ्गं प्रकृते खलतिकशब्दस्य न भवति। तदेव उक्तवान् खलु अत्र खलतिकशब्दस्य लुप्तप्रत्ययान्तस्य प्रकृतिवत् पुल्लिङ्गत्वं न भवति, किन्तु एकवचनमेव इति भावः। परन्तु एकवचनमेव भवति इति। यतः खलतिकस्य इति एकवचने उक्तं वर्तते। अतः तस्मात् अदूरभवानि यानि वनानि सन्ति तानि खलतिकं वनानि सन्ति। अतः वनानि इति नपुंसकलिङ्गे वर्तन्ते, अतः खलतिकम् इत्यपि नपुंसकलिङ्गे भवति। परन्तु
बहुवचने न भवति। कुतः? यतः तस्य प्रकृतिः या वर्तते खलति कस्य इति षष्ठ्यन्ता सा प्रकृतिः एकवचने अस्ति। अतः तत्र खलतिकादिषु वचनं नाम वचनमेव तत्र अतिदिष्टं भवति। अतः खलतिकादिषु वचनम् इत्यनेन वार्तिकेन तत्र एकवचनमेव प्रकृतेः स्वीक्रियते, तस्याः प्रकृतेः लिङ्गम् अर्थात् पुंलिङ्गत्वं तु न स्वीक्रियते। अतः खलतिकं वनानि इति वयं कथयामः। खलतिकादीनि अन्यानि शब्दस्वरूपाणि कानि तत्तु द्रष्टव्यं स्यात्। समीचीनं। ततः परं तत्र इतोपि एकं वार्तिकं मनुष्यलुपि प्रतिषेधः इति। मनुष्यलुपि, मनुष्यस्य लुप्, मनुष्यलुप्, तस्मिन् मनुष्यलुपि प्रतिषेधः, प्रतिषेधः नाम निषेधः इति। किमुच्यते मूले? मनुष्यलक्षणे लुबर्थे विशेषणानां न इति। तत्र ग्रन्थकर्ता व्याख्याता कथयति वार्तिकमिदं नाम इदं वार्तिकं वर्तते। ततः परं कथयति मनुष्यलक्षण इति। एवं किल मूले उक्तं खलु मनुष्यलक्षणे लुबर्थे विशेषणानां न इति। मनुष्यलुपि प्रतिषेधः इति उच्यते खलु, विशेषणानां न किन्न तदेव युक्तवद्भावः न इत्यर्थः। तदेव व्याख्याता कथयति मनुष्यात्मके लुप्तप्रत्यये यानि विशेषणानि तेषां प्रकृतिवल्लिङ्गवचनप्रतिषेधः इत्यर्थः। एवं किल, नाम एवं रीत्या तत्र अर्थः उच्यते इति। अग्रिमवार्तिकं मनुष्यलुपि प्रतिषेधः। अत्र मनुष्यस्य लुप्, मनुष्यलुप्, तस्मिन् मनुष्यलुपि प्रतिषेधः नाम तत्र व्याख्यात्रा उच्यते खलु वार्तिकमिदं मनुष्यलक्षण इति मूले उक्तं तत्र मनुष्यलक्षणे लुबर्थे विशेषणानां न इति। किं किल, नाम न इति अर्थः कुतः उच्यते? प्रतिषेधः इति यद् वार्तिके पठितं तस्मात् प्रतिषेध इति शब्दात् प्रकृते अर्थः लभ्यते। नाम मनुष्यलुपि सति युक्तवद्व्यक्तिभावः यः उक्तः लुपि युक्तवद्व्यक्तिवचने सः युक्तवद्भावः अत्र न भवति। एवं खलु। अतः एव तत्र वार्तिकस्य अर्थकथनावसरे उक्तं मनुष्यात्मके लुप्तप्रत्यये यानि विशेषणानि तेषां प्रकृतिवल्लिङ्गवचनप्रतिषेधः इत्यर्थः। सम्यक्। मनुष्यात्मके लुप्तप्रत्ययार्थे उदाहरणे स्पष्टता भविष्यति। किमुदाहरणं दत्तं तत्र चञ्चा अभिरूप इति मूले उक्तं चञ्चा अभिरूपः इति। तत्र उच्यते चञ्चा अर्थात् तृणमयी प्रतिमा इति। एवं खलु। तृणमयी नाम तृणयुक्ता, तृणैः निर्मिता अथवा तृणसदृशी, तृणमयी प्रतिमा काचित् प्रतिमा भवति। प्रतिमा अर्थात् विग्रहविशेषः। एवं खलु। इत्येव किल। अथवा मूर्तिः इत्यपि वक्तुं शक्यते। प्रतिमाशब्दस्य मूर्तिः इत्यपि अर्थः भवति। तर्हि तत्र उच्यते चञ्चा नाम तृणमयी प्रतिमा इति उक्तवान् खलु व्याख्याता। ततः अग्रे तत्सदृशः मनुष्यः चञ्चा, तृणमयी प्रतिमा चञ्चा इति उच्यते। आकारान्तः सः शब्दः। तत्सदृशः यः मनुष्यः सः अपि चञ्चा इत्येव भवति। कथम् इति चेत् तत्र विधानं वर्तते। अग्रे उच्यते इवे प्रतिकृतौ इत्यधिकारे संज्ञायाम् इति कनः लुम् मनुष्येति लुपु अर्थात् इवे प्रतिकृतौ इति अधिकारः अग्रे पठिष्यते। तत्र संज्ञायाम् इत्यनेन सूत्रेण कन् प्रत्ययः उच्यते।
प्रतिकृत्यर्थे इवे प्रतिकृत्यर्थे तत्सर्वम् अग्रे पठिष्यते। अर्थात् चञ्चासदृशः मनुष्यः चञ्चा भवति इत्यस्मिन् अर्थे चञ्चा इत्यस्मात् शब्दात् कन् इति प्रत्ययः उच्यते। समीचीनम्। तस्य लुम् मनुष्ये इति अग्रे पठिष्यते। तेन लुप् भवति खलु। किम् अवशिष्टं? चञ्चा इत्येव अवशिष्टं। तर्हि तत्र उच्यते अत्र लुप् प्रत्ययान्तस्य चञ्चाशब्दस्य मनुष्ये वाच्ये प्रकृतिवल्लिङ्गत्वं न तु तद्विशेषणस्य अभिरूपशब्दस्य इति भावः। चञ्चा इति विशेष्यपदम्, अभिरूपः इति विशेषणपदम्। अभिरूप इति शब्दस्तु तत्र पुल्लिङ्गे दृश्यते, एवं खलु। अतः तद्वत् लिङ्गत्वं तस्य विशेषणस्य न भवति। अभिरूपः पुल्लिङ्गे वर्तते चेत् चञ्चा इति स्त्रीलिङ्गे एव भवति। कुतः? यतः तस्य तत्र प्रकृतिः या वर्तते सा प्रकृतिः तत्र चञ्चा इत्यस्य प्रकृतिः स्त्रीलिङ्गं किल, एवं खलु। अतः अत्र किम् उक्तम्? अत्र लुप्तप्रत्ययान्तस्य चञ्चाशब्दस्य मनुष्ये वाच्ये प्रकृतिलिङ्गत्वं, नाम प्रकृतेः यल्लिङ्गं तदेव लिङ्गं भवति, न तु विशेषणस्य लिङ्गं तु न भवति इति, अभिरूपशब्दस्य इति, एवं किल। अर्थः कः उक्तः वार्तिकस्य? मनुष्यलुपि प्रतिषेधः। नाम कस्य प्रतिषेधः इति चेत् तत्र उक्तम् अत्र लुप्तप्रत्ययान्तस्य चञ्चा नैव। अर्थः कः? अर्थः आसीत् मनुष्यात्मके लुप्तप्रत्ययार्थे यानि विशेषणानि तेषां प्रकृतिवल्लिङ्गवचनप्रतिषेधः इत्यर्थः। आम् आम् आम्। तत्र अभिरूपः इति विशेषणं खलु वर्तते, न तु तद्विशेषणस्य अभिरूपशब्दस्य इति उच्यते खलु। तर्हि तस्य लिङ्गं किम्? अभिरूपः इत्यत्र किं लिङ्गं दृश्यते? पुंलिङ्गं। तल्लिङ्गं चञ्चा इति शब्दस्य न भवति, एवं किल। नाम अयं निषेधः कस्य वर्तते? विशेषणानां चाजातेः इत्यस्य निषेधः वर्तते, एवं खलु। विशेषणानां चाजातेः इत्यत्र च किमुक्तं? लुबर्थस्य विशेषणानामपि तद्वद्लिङ्गवचने स्तः जातिं वर्जयित्वा, अतः पञ्चालाः रमणीयाः इत्युक्तं खलु। तर्हि चञ्चा इति या वर्तते एवं किल, सा अभिरूपः अस्ति इत्युच्यते। एवं किल। तत्र नाम तृणमय्या प्रतिमा वर्तते चञ्चा, तद्वत् यः मनुष्यः अभिरूपः सः चञ्चा मनुष्यः इत्येव भवति। नाम अभिरूपः इत्यस्य यल्लिङ्गं वर्तते तल्लिङ्गं चञ्चा इत्यस्य न भवति। कुतः? मनुष्यलुपि प्रतिषेधः इति वचनेन। तत्र मनुष्यलक्षणे लुबर्थे विशेषणानां न, विशेषणानां किन्न, विशेषणानां तत्र प्रकृतिवत् लिङ्गं न इत्येव खलु। अस्तु, पुनः एकवारं पठामः। चञ्चा तृणमयी प्रतिमा तत्सदृशः मनुष्यः चञ्चा इवे प्रतिकृतौ इत्यधिकारे संज्ञायामिति कनः मनुष्येति लुप्। अस्तु, स्पष्टम्। अग्रे अत्र लुप्तप्रत्ययान्तस्य चञ्चाशब्दस्य मनुष्ये वाच्ये, लुप्तप्रत्ययान्तः कः? चञ्चाशब्दः। तस्य किं लिङ्गं? स्त्रीलिङ्गं खलु। मनुष्ये वाच्ये प्रकृतिलिङ्गत्वं, नाम चञ्चा इति या प्रकृतिः तस्याः किं लिङ्गं? स्त्रीलिङ्गं। न तु तद्विशेषणस्य, सत्यं, तस्य विशेषणं किम्? अभिरूपः इति।
तद्वत् तस्य लिङ्गं न भवति, अन्यथा चञ्चः इति भवति स्म। अथवा आकारान्तत्वमेव यदि, तर्हि विश्वपा इति शब्दवत् चञ्चाः इति भवति स्म, न तु तद्विशेषणस्य अभिरूपशब्दस्य इति भावः इति अर्थः वर्तते इति। एवं किल। अग्रे कथयति व्याख्याता इति युक्तवद्भावप्रकरणम्। मूले तु इदं न उक्तं, मूले इति युक्तवद्भावप्रकरणम् इति नोक्तम् इति व्याख्याता कथयन् अस्ति। नाम एतावता युक्तवद्भावप्रकरणं समाप्तिं गतम्। अग्रे कथयति अथ प्रकृतमारभते इति। युक्तवद्भावप्रकरणं च एतत् सर्वमपि प्रथमाध्यायसम्बद्धं भवति। यतः प्रथमाध्यायस्य द्वितीयपादस्य एव अत्र सूत्राणि अस्माभिः पठितानि, तत्सूत्रसम्बद्धानि एव च वार्तिकानि अत्र पठितानि। नाम प्रथमाध्यायस्थसूत्रसम्बद्धानि एव च वार्तिकानि अत्र अस्माभिः पठितानि इत्यर्थः। एवं खलु। तर्हि तत्र इदानीं प्रकृतम् आरभते, नाम पुनः तदेव यत्र जनपदे लुप् इति आरब्धम् आसीत् खलु, तर्हि तदेव जनपदे लुप् इति सूत्रं भवन्तः स्मरन्ति। अशीतितमं सूत्रं नैव, एकाशीतितमं सूत्रम्, एवं खलु। क्षणमेकम्, आम्, एकाशीतितमं सूत्रं जनपदे लुप् इति पठितम्। इदानीं द्व्यशीतितमं सूत्रं ततः अग्रिमम् अधुना पठ्यते। तच्च सूत्रम् एवं भवति, कथं वर्णादिभ्यश्च इति। तत्र वर्णादिभ्यः इति पञ्चमीविभक्तेः एकवचनं भवति, च इति अव्ययपदं भवति। वर्णा आदिः येषां ते वर्णादयः तेभ्यः वर्णादिभ्यः इति तत्र विग्रहः उच्यते। एवं खलु। च इति अव्ययपदं भवति। सूत्रार्थमपि कुर्मः, परन्तु ततः पूर्वं वर्णादिगणे केचन शब्दाः पठिताः वर्तन्ते यदि, तेषां शब्दानां पाठः द्रष्टव्यः। नाम के शब्दाः तस्मिन् वर्णादिगणे पठिताः वर्तन्ते इति। सम्यक्। ते च शब्दाः एवं भवन्ति। पठामि। वर्णा, शृङ्गी, शाल्मली, शुण्डी, शयाण्डी, पर्णी, ताम्रपर्णी, गोदा, आलिङ्ग्यायन, जालपदी, जानपदी, जम्बू, पुष्कर, चम्पा, तदनन्तरं पम्पा, वल्गु, उज्जयिनी, गया, मथुरा, तक्षशिला, उरसा, गोमती, वलभी इति वर्णादिः। नाम अयं वर्णादिगणः। सम्यक्। इदानीं सूत्रार्थं प्रति आगन्तव्यम्। किं कथयति व्याख्याता? जनपदे लुप् इत्युत्तरम् इदं सूत्रम्। नाम जनपदे लुप् इति सूत्रानन्तरम् इदं सूत्रं पठितं वर्तते। सम्यक्। तत्रुच्यते वर्णादिभ्यः परस्य चातुरर्थिकप्रत्ययस्य लुप् स्यात् इति सूत्रस्य अर्थः। जनपदे लुप् इत्यतः लुप् आगच्छति खलु, अतः। तर्हि तत्र उच्यते पूर्वेण एव सिद्धे। किमर्थम् इदं? नाम पूर्वेण सूत्रेण एव सिद्धे इदं सूत्रं कुतः? किमर्थम् इदं सूत्रम् इत्यतः आह। अतः कथयति, किं कथयति? अजनपदार्थः आरम्भः इति मूले उक्तम्। अजनपदार्थः अयम् आरम्भः। पूर्वं तु जनपदे गम्यमाने एव लुप् इति उच्यते स्म। अधुना तु जनपदभिन्ने अर्थे गम्यमाने अपि लुप् वक्तव्यः, तदर्थम् अयम् आरम्भः इत्युच्यते। एवं किल। आम्, अग्रे कथयति वर्णानामिति। मूले पश्यन्तु। वर्णानाम् अदूरभवं नगरं वर्णाः इति तत्रुच्यते। वर्णा नाम नदी, काश्याः उत्तरतः प्रसिद्धा।
अवयवाभिप्रायं पूजार्थं वा बहुवचनम् एवं खलु नाम वर्णानद्याः तटादीनि यानि अवयवभूतानि वर्तन्ते तेषाम् अभिप्रायप्रकटनार्थम् अत्र बहुवचनं प्रयुक्तम् अथवा पूजार्थम् अथवा सम्माननार्थं वा बहुवचनं प्रकृते प्रयुक्तं वर्तते वर्णानाम् इति। यद्यपि सम्माने बहुवचनविधानं तु पाणिनिना नोक्तं, प्रयोगवशादेव तत्र आश्रीयते एवं खलु। अतः प्रकृते इत्थं व्याख्याता कथयति। ततश्च अग्रे कथयति वर्णानाम् अदूरभवं नगरं वर्णाः इत्युच्यते एवं किल। अत्र कथयति लुप्तप्रत्ययान्तस्य वर्णाशब्दस्य नगरे वाच्ये प्रकृतिवत् स्त्रीलिङ्गं बहुवचनं च इति। अत्र नगरम् अस्माकं वाच्यं वर्तते एवं खलु। तर्हि प्रकृते वर्णानाम् अदूरभवं नगरम् इत्यस्मिन् अर्थे अस्माभिः अदूरभवश्च इत्यनेन सूत्रेण तत्र अणप्रत्ययः कर्तव्यः। वर्णा आम् अण सुब्लुक् वर्णा अण एवं किल। अणः वर्णादिभ्यश्च इत्यनेन लुपु किम् अवशिष्टं वर्णा इति एवं किल। तत्र उच्यते किम् अत्र लुप्तप्रत्ययान्तस्य वर्णाशब्दस्य नगरे वाच्ये प्रकृतिवत् स्त्रीलिङ्गं बहुवचनं च केन लुपियुक्तवद्व्यक्तिवचने एवं खलु तेनैव खलु। अतः प्रकृते युक्तवत् व्यक्तिः का नाम युक्तस्य अर्थात् प्रकृतेः व्यक्तिः वचनं च का चेत् स्त्रीलिङ्गं वर्तते बहुवचनं च वर्तते। अतः नगरम् इत्यस्य कृते वर्णाः इति यः शब्दः अत्र उपयुज्यमानः वर्तते तस्यापि स्त्रीलिङ्गं बहुवचनमेव च भविष्यति। अतः तत्र इदं नगरं यद्नगरं वर्णानाम् अदूरभवं वर्तते तन्नगरं वर्णाः नगरमिति नपुंसकलिङ्गे पश्यन्तु, परन्तु वर्णाः इति स्त्रीलिङ्गे अपि च तत्र बहुवचने एव भवति इति युक्तवद्भावकारणात् नाम लुपियुक्तवद्व्यक्तिवचने। तस्यैव युक्तवद्भावस्य अत्र विषयः अयं पुनः आगतः यस्य सूत्रकारेण खण्डनं कृतं नाम प्रत्याख्यानं पूर्वं कृतम् इति। समीचीनं, परन्तु तदेव प्राचामाचार्याणाम् अनुरोधेन सूत्रकारेण तदिदं सर्वमत्र उच्यमानं वर्तते इति। समीचीनम्। आम्, तर्हि तद् व्याख्यात्रा एतत् सूत्रगतः विशेषः उक्तः, एतावानेव च विशेषः अस्मिन् सूत्रे भवति। सम्यक्। इदानीं वयम् अग्रिमं सूत्रं पठामः। साक्षात् अष्टाध्याय्याः क्रमे अग्रिमं सूत्रं भवति। तत्र लुपः प्रकरणे एव वयं स्मः। लुपः प्रकरणे तृतीयं सूत्रं किं शर्करायाव इति। लुबित्यनुवर्तते अर्थात् जनपदे लुपु इत्यस्मात् लुपित्यनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एतत् सर्वमपि आयाति। अग्रे कथ्यते प्रत्यासत्या चातुरर्थिकस्य इति लभ्यते। नाम प्रकृते कस्य लुप् इति आकाङ्क्षायां प्रत्यासत्तिः नाम तद् प्रसङ्गानुरोधेन अथवा सामीप्येन समीपस्थः अत्र अर्थः कः के अर्थाः इति चेत् चत्वारः अर्थाः तदस्मिन् अस्ति इति देशे तन्नाम्नि तेन निवृत्तम् तस्य निवासः अदूरभवश्च इति। अतः चातुरर्थिकस्य प्रत्ययस्य लोपः भवति इत्यर्थः। तदाह अस्मादिति ठक् छौ च नैव ठक् छौ च तु आमाम् एतत् सम्बद्धः एव विषयः वर्तते ठक् छौ च इति। युगपत् सूत्रद्वयम् अत्र उच्यमानं वर्तते। तर्हि तत्र अस्मादिति आदौ एतावदेव पठामः।
मूले उक्तं खलु अस्मात् चातुरर्थिकस्य वा लुप् स्यात् इति। नाम अस्मात् चातुरर्थिकप्रत्ययस्य विकल्पेन लुप् भवति इति। सम्यक् इति एतावद् उक्त्वा प्रयोगाः अग्रे वक्ष्यन्ते। नाम शर्करा इति एकः एव शब्दः अत्र विवक्षितः वर्तते, तस्य सर्वेपि प्रयोगाः अग्रे वक्ष्यन्ते। तत्र यद्यपि सद्यः एतत् सूत्रानुसारमेव प्रयोगः यदि चिन्तनीयः तर्हि तत्र तदेव शर्करा इत्यस्मात् शब्दात् तत्र सद्यः नाम चातुरर्थिकः प्रत्ययः यदि वक्तव्यः तर्हि सः अण् इत्येव वक्तव्यः। एवं किल। विशेषविधानाभावे औत्सर्गिकः अण् एव वक्तव्यः। शर्करा इत्यस्मात् अण् इति प्रत्ययः, तस्य लुप् एतेन विकल्पेन क्रियते। केन? शर्कराया वा इत्यनेन। परन्तु अस्मात् केवलः अण् एव न भवति, अन्यौ अपि प्रत्ययौ अत्र विवक्षितौ स्तः। तौ कौ इति चेत् तदुच्यते किं? ठक् छौ च इति। अग्रिमं सूत्रं तत्र प्रथमं पदं ठक् छौ, प्रथमाविभक्तेः बहुवचनान्तं भवति। ठक् च छश्च, ठक् छौ इतरेतरयोगद्वन्द्वः तत्र भवति। च इति अव्ययपदं भवति। सम्यक्। तत्र कथयति व्याख्याता शर्करायाः इति अनुवर्तते। नाम गतसूत्रात् शर्करायाः इत्यस्य पदस्य अनुवर्तनं भवति। तदाह शर्कराया एतौ स्त इति। मूले पश्यन्तु, शर्करायाः एतौ स्तः। नाम शर्करा इति शब्दात् एतौ प्रत्ययौ भवतः। कौ? ठक् प्रत्ययः, च प्रत्ययः। सम्यक्। अग्रे कथयति ठच् ककाविति। मूले उक्तं किं पश्यन्तु, कुमुदादौ वराहादौ च पाठसामर्थ्यात् पक्षे ठच् ककौ। नाम कुमुदादिगणे अपि शर्कराशब्दः पठितः, वराहादिगणे अपि शर्कराशब्दः पठितः। अतः तत्र पाठसामर्थ्यात् पक्षे ठच् ककौ अपि भवतः इति। तत्र व्याख्याता नाम कुमुदादित्वात् ठच्, वराहादित्वात् कक्। केन? उञ्छणकठचेलसेन इति सूत्रं पठितं खलु। तत्र एतद् गणद्वयं पठितं। कुमुदादिगणो पठितः, वराहादिगणः अपि पठितः। तत्र अस्माभिः कुमुदादिगणे पठितेभ्यः शब्देभ्यः ठच् प्रत्ययः पठितः, वराहादिगणे पठितेभ्यः शब्देभ्यः कक् इति प्रत्ययः पठितः इति विवेकः। समीचीनं। तर्हि कति प्रत्ययाः सम्पन्नाः शर्कराशब्दात्? एकः तु औत्सर्गिकः अण्। समीचीनं। द्वितीयः ठक्, तृतीयः छ, ठक् छौ च इत्यनेन। चतुर्थः ठच्, कुमुदादिगणे पाठसामर्थ्यात् शर्कराशब्दस्य। पञ्चमः कक्, वराहादिगणे पाठसामर्थ्यात्। एतावान् विषयः स्पष्टः। लुपः तु वक्ष्यते, लुपः विषये तु वक्ष्यते। अग्रे उक्तं मूले वाग्रहणेति। मूले पश्यन्तु, वाग्रहणसामर्थ्यात् पक्षे औत्सर्गिकोऽण् इति। शर्करा या वा इति उक्तं खलु। नाम शर्करा आम्, नाम तत्र अस्मात् चातुरर्थिकस्य वा लुप् स्यात्। नाम एकस्मिन् एव पक्षे लुप् भवति इति। एवं खलु। तर्हि यस्मिन् पक्षे यस्य लुप् भवति सः अण्, स च औत्सर्गिकः अण्। यस्मिन् पक्षे लुप् न भवति तत्र तु एते चत्वारः प्रत्ययाः भवन्ति एव। के? ठक्, छ, अपि च अस्माकम् एषः ठच् कक्। एवं खलु। अस्तु, पश्यामः अग्रे। अणः अपि लुप् विकल्पेन, तस्यापि नित्यः लुप् न इति। अतः अग्रे किं कथयति व्याख्यातारं पश्यामः। अन्यथा तत्र पाठसामर्थ्यादेव ठचः ककश्च लोपविकल्पसिद्धेः तद्वैयर्थ्यात् इति भावः इति।
नाम तत्र पाठसामर्थ्यादेव क्व तत्र वाग्रहणसामर्थ्यात् पक्षे औत्सर्गिकः अण इति उच्यते खलु। पाठः कस्य क्रियते? अन्यथा तत्र पाठसामर्थ्यादेव नाम कुमुदादिगणे वराहादिगणे च सामर्थ्यादेव ठचः ककश्च ठच् प्रत्ययः विहितः कक् प्रत्ययः विहितः लोपविकल्पसिद्धेः नाम लोपविकल्पस्य सिद्धिः भवति तद्वैयर्थ्यादिति भावः। नाम लोपस्य विकल्पः एव साधनीयः। तर्हि तु कुमुदादिगणे अथवा तत्र वराहादिगणे शर्कराशब्दस्य पाठसामर्थ्यादेव प्रकृते लोपः नाम लोपस्य विकल्पः सिद्धः भवति स्म। अतः वाग्रहणं न क्रियते स्म चेदपि चिन्ता न भवति स्म। केवलं सूत्रम् एतावदेव वक्तव्यं शर्करायाः इति। तथापि वाग्रहणं यद् कृतं तेन किं ज्ञायते? तेन ज्ञायते वाग्रहणसामर्थ्यात् पक्षे औत्सर्गिकः अण नाम पक्षे औत्सर्गिकः अण अपि भवति इति। तस्य च लुब् विकल्पः इत्युक्तं। नाम तस्य औत्सर्गिकस्य अणः लुपः विकल्पः भवति। नाम सः विकल्पेन लुप्यते। नाम औत्सर्गिकः यः अण तस्य अणः विकल्पेन लोपः भवति। नाम सः अण एकस्मिन् पक्षे लुपं प्राप्नोति, एकस्मिन् पक्षे सः अण अपि तिष्ठति। तर्हि अणः लुप्युक्तम् एकं रूपम्, अणायुक्तम् एकं रूपं, रूपद्वयं जातं खलु। ठक् प्रत्ययेन सहितम् एकं रूपं, छ प्रत्ययसहितम् एकं रूपं यत् ठक् छौ च इत्यनेन विधीयते। ठच् प्रत्ययसहितम् एकं रूपं कुमुदादिगणे पाठसामर्थ्यात्, कक् प्रत्ययपक्षे च एकं रूपं, षष्ठं च रूपम्, अर्थात् आहत्य अत्र षड् रूपाणि भवन्ति। एवं खलु। अतः कथयति व्याख्याता क्रमशः एकमेकं व्याख्याति। अत्र तदेव नाम कथं विकल्पः सिद्धः वर्तते। एवं खलु। नाम औत्सर्गिकः यः अण तस्य लुप् विकल्पेन उच्यते। केन? शर्करायाः वा इत्यनेन। एवं खलु। नाम एकस्मिन् पक्षे एव तस्य लुप्, अपरस्मिन् पक्षे तस्य लुप् न। अपि च कुमुदादि ठक् छौ छ इति प्रत्ययोः तु विधानं भविष्यति एव पक्षे यत्र लुप् न भवति। अपि च कुमुदादिगणे पाठसामर्थ्यात् ठजपि भविष्यति, वराहादिगणे पाठसामर्थ्यात् कक् अपि भविष्यति इति विवेकः। तत्र अस्मिन् सिद्धान्ते अत्र विशेषतया बुद्धिः कर्तव्या सम्यक्। अतः तत्र कथयति शर्करा इति। तत्र किमुच्यते? अणो लुपि युक्तवद्भावे रूपम् इति। नाम शर्करा इत्यस्मात् शब्दात् अण इति प्रत्ययः क्रियते। कस्मिन् अर्थे च सः अण कर्तव्यः इति चेत् तदेव शर्कराः सन्ति अस्मिन् देशे, नाम तदस्मिन्नस्तीति देशे तन्नाम्नि इति अर्थः स्वीकर्तुं शक्यते। अथवा शर्करया निर्वृत्तम् इति अपि अर्थः स्वीकर्तुं शक्यते वा? व्याख्यात्रा सः अर्थः न स्वीकृतः खलु। तत्र उच्यते प्रथमावृत्तिकारेण विग्रहः प्रदर्शितः। शर्कराः प्रायेण अस्मिन् देशे नाम अस्मिन् देशे सन्ति, सः देशः शर्करा इति भवति। एवञ्च ठक् छौ च इत्यत्र तु अन्यानि रूपाणि साधितानि एव। तर्हि प्रकृते शर्करा इति शब्देन किं ग्राह्यं? शर्करा नाम मधुरपदार्थविशेषः, एवं खलु। तदेव शुक्लत्वं यस्मिन् वर्णे दृश्यते खलु, आम् शुक्लत्वं दृश्यते तस्मिन्। अपि च मधुरपदार्थविशेषः पेयद्रव्येषु खाद्यद्रव्येषु च अस्माभिः उपयुज्यते।
शक्कर् इति हिन्द्यां कथयन्ति अथवा चीनी इत्यपि कथयन्ति। तर्हि तत्र विग्रहः कथं कर्तुं शक्यते? शर्कराः सन्ति अस्मिन् देशे, एवं खलु? पर्याप्ता शर्करा नाम महती शर्करा, आधिक्येन या शर्करा यस्मिन् देशे वर्तते, आधिक्यार्थः तु द्रष्टव्यः, परन्तु शर्करा नाम किञ्चिदेव शर्करा यस्मिन् देशे अस्ति सः देशः शर्करादेशः अथवा शार्करः देशः इति तु वक्तुं न शक्यते। परन्तु तत्र अस्माभिः पर्याप्तता, तत्र प्रयोगानुरोधेन प्राचुर्यमपि द्रष्टव्यम्। एवं रीत्या तर्हि अर्थसङ्गतिः तत्र कर्तव्या, यद्यपि व्याख्याता अपि कथयिष्यति, परन्तु सद्यः न कथयन्नस्ति, अग्रे कथयिष्यति। तर्हि तत्र कथयति, प्रथमं रूपं पश्यन्तु, शर्करा। तदेव शर्कराः सन्ति अस्मिन् देशे इत्यस्मिन् अर्थे तत्र अणप्रत्ययः, औत्सर्गिकः अण्, तस्य लुक् भवति। शर्करा अण् लुक् न लुप् भवति, केन? शर्कराया वा विकल्पेन भवति। अतः लुपियुक्तवद्भावे सति तत्र प्रकृतेः यल्लिङ्गं यद्वचनं तदेव तत्र निष्पन्नस्य रूपस्यापि भवति। अतः शर्करा, तत्र अयं जनपदः अथवा अयं देशः शर्करा इति भवति, तत् स्त्रीलिङ्गे एव तिष्ठति। समीचीनम्। अग्रे कथयति शार्करं, तदर्थं कथयति अणिरूपं, नाम अणि प्रत्यये परतः इदं रूपं भवति, किं? शार्करं। तर्हि तत्रापि नाम यस्मिन् पक्षे लुप् न भवति, शर्करा अण्, अत्र तु लुप् न जातः, अतः लुपियुक्तवद्भावः अपि प्रकृते न भवति। अतः शर्करा अण्, आदिवृद्धिः, शार्करा अ, आकारलोपः, शार्कऋ शार्कर, सु अं शार्करम्, नपुंसकत्वं च लोकात्, एवं खलु इति। अथवा नगरमपि स्वीकर्तुं शक्यते, अत्र तु नगरार्थे न स्वीकर्तव्यम् इति नास्ति अयं विचारः, एवं किल। नाम देशविशेषत्वेन नगरमपि गृहीतुं शक्यते एव खलु। अतः यदि देशविशेषः एव ग्राह्यः तर्हि तस्य नपुंसकत्वं लोकात्। सम्यक्। एवमेव अग्रे शार्करिकम् इति रूपं, तत्र ठक् छौ च इत्यनेन ठक्, तर्हि तदेव शर्कराः सन्ति अस्मिन् देशे इति अर्थे शर्करा इत्यस्मात् शब्दात् ठक् प्रत्ययः, आदिवृद्धिः, इकादेशः, अलोपः, आलोपः, शार्कऋ इक शार्करिक, ततः सु अं पूर्वरूपं शार्करिकम् इति रूपं सिद्ध्यति इति तृतीयं रूपं। चतुर्थं रूपं शर्करीयं, तत्र कथयति छेरूपम्, अर्थात् ठक् छौ छ इत्यनेन छ प्रत्यये सति इदं रूपं सिद्ध्यति। तर्हि शर्करा छ, तस्य ईयादेशः, शर्करा ईय, आलोपः शर्कऋ ईय शर्करीय, सु अं शर्करीयम् इति सिद्ध्यति। सम्यक्। अग्रे शर्करिकम् इति अस्ति खलु, तत्र कथयति ठचिरूपं, नाम कुमुदादिगणे पाठसामर्थ्यात् ठचिरूपं। तत्रापि तत्र आदिवृद्धिः न भवति, यतः निमित्तं नास्ति, ठकारस्य स्थाने इकादेशः, आलोपः, शर्करा इक शर्कऋ इक शर्करिकम्। अग्रे कथयति शार्करकं, तत्र ककीरूपं, वराहादिगणसामर्थ्यात् मुञ्छण् इत्यादिना ककि, तत्र शार्करम् इति सिद्ध्यति। तत्र कथयति ककिरूपम्, अर्थात् ककि सति आदिवृद्धिः भवति, शार्करा क, आलोपः शार्कऋ नैव, आलोपः तु न भवति, यतः तस्य निमित्तानि न सन्ति, अतः किं रूपं? शार्करकम् इति खलु। आमां, तर्हि ककि का स्थितिः? शर्करा कक् आदिवृद्धिः, शार्करा क, शार्करा क इत्यवस्थायां तत्र
ककः तु क एव खलु अवशिष्यते। तर्हि तस्मिन् ककारे परतः एषः आकारः यः अस्ति, शर्कराशब्दादेव खलु तत्र कक् इति प्रत्ययः क्रियते। अतः आदिवृद्धिः अङ्गीक्रियते, यतः सः कित् अस्ति, कः कक् इति। तर्हि तत्र विद्यमानः यः शर्करा इत्यत्र आकारः सः कुत्र गतः इति जिज्ञासा जायते, वा न वा? यस्येति चैतन्येन आलोपः उच्यते, परन्तु परतः यः प्रत्ययः वर्तते कक्, तस्य क इति अवशिष्यते। सः क इति प्रत्ययः न तु अजादिः अस्ति न च यकारादिः अस्ति। अतः यचिभम् इत्यनेन भसंज्ञा अत्र न प्राप्नोति। भसंज्ञा यदि न प्राप्नोति तर्हि शार्करा इत्यत्र विद्यमानस्य आकारस्य लोपः कथम्? एवं किल? लोपः यदि न स्यात् तर्हि शार्करकम् इति रूपं कथम्? ककि सति शार्कराकम् इति खलु रूपं स्यात्, न च अस्मिन् विषये एषः अपि कथयति व्याख्याता। न अस्माकं जिज्ञासा जाता अस्ति, परन्तु कथं वा समाधानं, तत्र विग्रहं तु कथयति अग्रे किं ककि रूपं, ततः परं कथयति शर्कराः सन्ति अस्मिन् इत्यर्थः। शर्कराभिः निर्वृत्तम् इति वा, नाम शर्कराभिः निर्वृत्तं यद्भवति तदपि अत्र वक्तुं शक्यते। अतः अत्र आकारलोपः कथम् इति जिज्ञासा जायते, तत् चिन्तनीयम्। यतोहि भसंज्ञा न बुध्यते। ककि परतः कथं वा भसंज्ञया यदि भाव्यं तर्हि परतः अजादिप्रत्ययः अपेक्षितः अथवा यकारादिः प्रत्ययः अपेक्षितः। केन? यचिभम् इत्यनेन। भसंज्ञा विधायकञ्च सूत्रम् एकमेव। अव्ययानां भमात्रेटि लोपः न, सः विषयः भिन्नः। भस्याढे तद्धिते न, तदपि नास्ति। अतः शार्कराकम् इति खलु स्यात्, शार्करकम् इति कथम्? अतः पाठभेदः अत्र निश्चयेन एकवारम् अस्माभिः द्रष्टव्यः। पुस्तकान्तरे पश्यन् अस्मि, तत्र शार्करकम् इत्येव लिखितवान् अस्ति, परन्तु भसंज्ञा कथं भवति इति तु सद्यः न स्फुरति। द्रष्टव्यम्, अत्र द्रष्टव्यम्, अत्र चिन्तनं कर्तव्यं। पाठभेदं सकृत् पश्यामि। अतः प्रकृते मया पाठान्तराणि अपि दृष्टानि, सर्वत्र शार्करकम् इत्येव वर्तते। शार्करकम् इति यदि अस्ति तर्हि तु तत्र चिन्तनीयः विषयः। एकवारम् अन्तिमः प्रयासः कर्तुं शक्यते। तत्र अस्माभिः गणपाठे वराहादिगणः एकवारं द्रष्टव्यः। तस्मिन् गणे शर्करा इति शब्दः पठितः वा शर्करा इति अकारान्तः शब्दः पठितः? यदि तु अकारान्तः पठितः तर्हि अस्माकं क्लेशः एव तत्र नास्ति। अतः वराहादिगणं पुनः पठन् अस्मि। वराह, पलाश, पलाश, शेरीष, शिरीष, पिनद्ध, निबद्ध, बलाह, स्थूल, विदग्ध, विजग्ध, निमग्न, निभग्न, बाहु, खदिर, शर्करा इति शब्दः तत्र वर्तते। वस्तुतः तदिदं न युज्यते इत्येव भाति। यतः ककि परतः तत्र आलोपव्यवस्था द्रष्टव्या, सा न ज्ञायते। न च अत्र तदपि पश्यामि। आतो लोप इति च, तेन किमुच्यते? इत्यजादौ आर्धधातुके इति परतः आकारान्तस्य अङ्गस्य लोपः भवति इति। आम्, तेन वा भवेत् इति मम भाति। अजाद्योः आर्धधातुकयोः ङितिटोः परयोः कित् वर्तते, परन्तु
अजादिः नास्ति सः अजाद्योः आर्धधातुकयोः ङीतिटोः नैव अजादिः नास्ति सः तु ककारादिः अस्ति पुनः तस्य आर्धधातुकसंज्ञा अस्ति वा न खलु धातोः अधिकारे विहितानामेव आर्धधातुकसंज्ञा भवति अतः कथम् अत्र लोपः अतः वस्तुतः शार्कराकम् इति रूपं स्यात् इति मम भाति तथापि शार्करकम् इति मूले अतीव स्पष्टतया लिखितं सर्वेपि पाठाः च अपि मया अत्र दृष्टाः तेषु सर्वेषु अपि च पाठेषु तत्र इत्थमेव पाठः लभ्यते तर्हि ककि परतः ककि सति तत्र शार्करकम् इति रूपं तु नितान्तं तत्र चिन्तनीयम् आं तत्र मूले नाम पूर्वं वराहादिगणस्य उदाहरणं किं दत्तमासीत् तदेकवारं पश्यामः उञ्छण् इत्यत्र किमुक्तवान् काश्यादिभ्यः इलः तृणादिभ्यः सः प्रेक्षादिभ्यः इनिः अस्मादिभ्यः रः वराहकुमुदादिभ्यः अन्ते भविष्यति खलु अस्तु वराहादिभ्यः कक् वराहकः वाराहकः तत्र युज्यते तत्र तु शब्दः एव कः अस्ति वाराह इति शब्दः वर्तते यदि ककि परतः भस्य लोपः अभविष्यत् तर्हि वाराहकः इत्यत्र हकारे परतः यः अकारः तस्यापि खलु लोपः अभविष्यत् परन्तु तथा न भवति खलु वा न वा अतः नितान्तम् एषः विषयः चिन्तनीयः भवन्तः सुधीयः श्रोतारः यदि अत्र कञ्चन विशेषं द्रक्ष्यन्ति तर्हि निश्चयेन एव मामपि सूचयिष्यन्ति इति अहं प्रार्थये समीचीनम् अतः किमुक्तं नाम व्याख्यात्र अन्ते किमुक्तं शर्कराः सन्ति अस्मिन् इत्यर्थः शर्कराभिः निर्वृत्तम् इति वा किञ्च अत्र विचारणीयः विषयः कः नाम अयं सर्वोऽपि विकल्पः नाम पक्षे लुप् एकस्मिन् पक्षे लुप् भवति अपरस्मिन् पक्षे अण् ठक् छ ठच् कक् एते पञ्चप्रत्ययाः भवन्ति पक्षे यत्र लुप् न भवति एवं खलु एकस्मिन् पक्षे एव अत्र लुप् भवति शर्करा इत्यस्मात् विहितस्य चातुरर्थिकस्य लुप् एकस्मिन्नेव पक्षे भवति अपरस्मिन् पक्षे न भवति तर्हि कथञ्चित् प्रकृते यः मूलशब्दः स्वीकृतः वर्तते सः शब्दः तु शर्करा इति आकारान्तः एव प्रकृते साक्षात् शर्करायाः इति दृश्यते शर्करायाः इति कस्य षष्ठी वक्तुं शक्यते आकारान्तस्य एव खलु एवमेव ठक्छौ च तत्रापि शर्करा इत्यस्यैव अनुवर्तनं भवति अतः ठकः विधानं छस्य च विधानं कस्मात् शब्दात् आकारान्तादेव खलु ततश्च कुमुदादौ यः पठितः शर्करा शब्दः सः अपि आकारान्तः शर्करा इत्येव अपि च ककि अपि आकारान्तः इत्येव खलु एवं किल परन्तु एकः मम स्मर्यते अत्र गोस्त्रियोरुपसर्जनस्य इत्यनेन ह्रस्वः भवितुमर्हति वा इति सद्यः एव बुद्धौ आगतं शर्करा इत्यस्य गोस्त्रियोरुपसर्जनस्य किं कथयति उपसर्जनगोशब्दस्य प्रातिपदिकस्य उपसर्जनस्त्रीप्रत्ययान्तस्य च प्रातिपदिकस्य ह्रस्वः भवति इति एवं किल अतिखट्वः अतिमालः इत्युच्यते तर्हि प्रकृते यः शर्करा इति शब्दः वर्तते सः ककि परतः उपसर्जनत्वं भजते वा इति चिन्तनम् अपि तत्र कर्तव्यम् वस्तुतः कक् इति उपसर्जनात् न भवति मुख्यात् एव शर्करा इति शब्दात् भवति खलु शर्कराः सन्ति अस्मिन् देशे ककसहितस्य अर्थः भवति सः देशविशेषः परन्तु यस्मात् कक् प्रत्ययः कृतः सः तु उपसर्जनभूतः न खलु सः तु मुख्यः एव अतः गोस्त्रियोरुपसर्जनस्य इत्यनेनापि अत्र ह्रस्वविधानं चिन्तनीयं भवतु नाम सद्यः यदि अस्मिन् विषये मम किमपि स्फुरितं भवति तर्हि अहम् अग्रिमपाठस्य आरम्भे वदिष्यामि अन्यथा एतत् सूत्रगतः विचारः
थक्छौ च इति सूत्रगतः विचारः अपि च शर्कराया वा इति सूत्रगतः च विचारः अत्रैव सम्पन्नतां गतः इति अस्माभिः चिन्तनीयं। समीचीनं भवतु। अत्र सद्यः अत्रैव मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। एवञ्च तद्धितेषु चातुरर्थिकप्रकरणस्यास्य एषः तत्र सप्तमः पाठः सम्पन्नतां गतः।